ॐ नं नमो भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटिब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुरच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनोच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शिक्षय शिक्षय समस्तभूतं शिक्षय शिक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय कामक्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्न विच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा। ॐ नं नमो भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटिब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुराच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनुच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शक्षय शक्षय समस्तभूतं शक्षय शक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय कामक्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्नविच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा। ॐ नं नमो भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटिब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुराच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनोच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शिक्षय शिक्षय समस्तभूतं शिक्षय शिक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय काम क्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्नविच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा। ॐ नं नमो भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटिब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुराच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनुच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शिक्षय शिक्षय समस्तभूतं शिक्षय शिक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय कामक्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्नविच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा। ॐ नं नमो भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटिब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुरच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनोच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शिक्षय शिक्षय समस्तभूतं शिक्षय शिक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय कामक्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्नविच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा। ॐ नं नमो भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटिब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुरच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनोच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शिक्षय शिक्षय समस्तभूतं शिक्षय शिक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय कामक्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्नविच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा। भगवते आकाशभैरवाय नमः। ॐ नमो भगवते आकाशभैरवाय निखिललोकप्रियाय प्रणतजनपरितापविमोचनाय सकलभूतनिवारणाय सर्वाभीष्टप्रदाय नित्याय सच्चिदानन्दविग्रहाय सहस्रबाहवे सहस्रमुखाय सहस्रत्रिलोचनाय सहस्राचरणाय करालाय अखिलरिपुसंहारणाय कारणाय करणाय अनेककोटि ब्रह्माण्डकपालमाला अलङ्कृताय नररूदिमांसभक्षणाय महाबलपराक्रमाय महादन्तराय विषमोचनाय परमन्त्र यन्त्र तन्त्र परविद्या विच्छेदनाय प्रसन्नवधमुखाम्बुजाय एहि आगच्छ आगच्छ ममाभीष्टम् आकर्षण आकर्षय आवेशय आवेशय मोहय मोहय भ्रामय भ्रामय द्रावय द्रावय तापय तापय साधय साधय बन्धय बन्धय भाषय भाषय क्षोभय क्षोभय भूतप्रेतादि पिशाचान् मर्दय मर्दय कुर्मद कुर्मद पाट्य पाट्य मोट्य मोट्य गुम्फय गुम्फय कम्पय कम्पय ताडय ताडय त्रोटय त्रोटय भेदय भेदय छेदय छेदय चण्डाविता वेगवान् सन्ततं गम्भीर विजृम्भणाय सङ्कर्षण सङ्कर्षण सङ्क्रामय सङ्क्रामय प्रवेशय प्रवेशय स्तोभय स्तोभय स्तम्भय स्तम्भय तोटय तोटय खेदय खेदय तर्जय तर्जय गर्जय गर्जय नादय नादय रोदय रोदय घातय घातय वेतय वेतय सकलरिपुरच्छेदनाय भिन्दय भिन्दय अन्धय अन्धय रुन्धय रुन्धय नर्दय नर्दय बन्धय बन्धय श्रीं ह्रीं क्लीं कल्याणकारणाय श्मशानन्दानन्दमहाभोगप्रियाय देवदत्तम् आनयानय दोनय दोनय कलेय कलेय मेलय मेलय प्रसन्नवत्सलाय प्रतिवदना दहनामृतकिरणनयनाय सहस्रकोटिवेताल परिवृताय मम रिपुनुच्चटनाय नेपय नेपय तापय तापय सेचय सेचय मोचय मोचय लोट्य लोट्य स्फोटय स्फोटय ग्रहण ग्रहण अनंत वासुकी तक्षक कर्कोटक पद्म महापद्म शंख गुलिक महानाग भूषणाय स्थावर जंगमानां विषं नाशय नाशय प्राशय प्राशय भस्मीकुरु भस्मीकृदु भक्तवत्सजलवन्नभाय सर्वस्थितसंहारकाय कथय कथय सर्वशत्रून् उद्रेकय उद्रेकय विद्वेषय विद्वेषय उत्सादय उत्सादय बाधय बाधय साधय साधय दह दह पच पच शोषय शोषय पोषय पोषय दूरज दूरज मारज मारज भक्षय भक्षय शिक्षय शिक्षय समस्तभूतं शिक्षय शिक्षय श्रीं ह्रीं क्लीं क्षरैं अनवरतताण्डवाय आपुदुद्धरणाय साधुजनाय तोषय तोषय भूषय भूषय पालय पालय शीलय शीलय कामक्रोध लोभ वत्सय मात्सर्यं शमय शमय दमय दमय त्रासय त्रासय शासय शासय क्षिति जल दहन मारुत गगन तरणी सोमात्मशरीराय शमदमोपरि तितिक्षा समाधानं श्रद्धां दापय दापय प्रापय प्रापय विघ्नविच्छेदजं कुरु कुरु रक्ष क्षरैं क्लीं ह्रीं श्रीं ब्रह्मणे स्वाहा।